ॐ भद्रं कर्णे विष्णुयामदेवाः भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैः सृष्टुवादुंसस्तनूभिः वशेमदेवहितन्यदायुः स्वस्ति नो इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो हरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलिद्विदं ब्रह्मासि त्वं साक्षात् त्वासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुच्चारणमवशिष्यम् अवपश्चात्ताते अवं पुरस्ताते अवोत्तरात्ताते। ॐ शान्ति शान्ति शान्ति।